तो करण संज्ञा विधायकम सूत्रमस्ति साधकतमम करण। यथा मया अनुभूतम यद सूत्रस्य यह अर्थः आचार्यैः तत्तद् ग्रन्थेषु लिखितः सः तस्य अर्थस्य वस्तुतः सम्यक् ज्ञानं भवति यदि वयं सूत्रघटकेषु पदेषु निर्वचनं करिष्यामः कुर्मः चेत् निर्वचनं कुर्मः निर्वचनं चेत् सम्यक् ज्ञानं भवति सूत्रार्थस्य। अतः साधकतमम् अथ च करणम् इति पदद्वयात्मकम् इदं सूत्रं। साधकतमम् इत्येकं पदं, करणम् इति द्वितीयं पदं। करणम् इति संज्ञाविधायकं, साधकम् इति तस्याः संज्ञायाः उद्देश्यभूतम्। अतः साधकतमम् उद्दिश्य करणसंज्ञा भवति अनेन सूत्रेण। तत्र विचारणीयः साधकतमम् इति पदस्य को अर्थः। तो धातुद्वयं वर्तते राध साध संसिद्धौ। तो राध इत्यस्य तु अत्र न तात्पर्यं, साध संसिद्धौ इति धातुः वर्तते। साध धातुना साधनोति अनेन इत्यस्मिन् विग्रहे करणे अर्थे लिट् प्रत्ययः भवति। अतः साध धातोः करणे अर्थे लिट् प्रत्यये कृते सति साधक इति शब्दः निष्पद्यते। जो संसिद्धि अर्थ में राध साध संसिद्धौ में जो साध धातु है, जो संसिद्धि अर्थ में है, उससे करण अर्थ में साधनोति अनेन, इस करणार्थक विग्रह करके करण अर्थ में जब लिट् प्रत्यय करते हैं तो साधक शब्द निष्पन्न होता है। साधनोति अनेन इति साधकः। अत्र साध धातुः वर्तते अथ च लिट् प्रत्ययः वर्तते साधक शब्दे। तत्र लिट् प्रत्ययः करणे अर्थे, साधक धातुः संसिद्धि अर्थे। तत्र संसिद्धि इत्यस्य किमर्थः? सम्यक् सिद्धिः संसिद्धि, सिद्धि फलम्। सिद्धि इत्यस्य सिद्धि इत्यनेन किं तात्पर्यं? सिद्धिः फलम्। लिट् प्रत्ययः करणार्थे यः लिट् प्रत्ययः भवति तस्य अर्थः भवति जनकत्वं, जनकता। एवञ्च सिद्धि इत्यस्य फलं, सिद्धि इत्यस्य अर्थः मया किम् उक्तं? फलम्। अर्थात् फलनिष्ठ जन्यता निरूपिता जनकता यत्र वर्तते सः भवति साधकः। कथमर्थः आगत? अयमर्थः कथं निष्पद्यते? साध धातोः संसिद्धि अर्थः सम्यक् सिद्धि संसिद्धि, सिद्धि फलं, लिट् प्रत्ययः करणे भवति। अत्र करणार्थक लिट् प्रत्ययस्य जनकता अर्थः, जनकतात जन्यता निरूपिता एव भवति। एवञ्च फलनिष्ठा या जन्यता, तादृश जन्यता निरूपिता जनकता यस्मिन् वर्तते, यत्र वर्तते सः भवति साधकः। अतिशयेन साधकः साधकतमम् इत्यस्मिन् विग्रहे अतिशायिने तमभिष्ठनौ इत्यनेन सूत्रेण तम प्रत्यय कृते सति साधकतमः इति शब्दः निष्पद्यते। तम प्रत्ययः प्रकर्षे अर्थे विद्यते। तम प्रत्ययः प्रकर्षे अर्थे जातः। प्रकृष्टत्वञ्च अथवा प्रकर्षत्वञ्च कुत्र विवक्षितं भवति? तो प्रकर्षत्वं क्रियायां। कस्यां क्रियायां? तो व्यापारात्मिकाया क्रिया वर्तते, तस्यां क्रियायां किं प्रकृष्टत्वं वर्तते? अथवा
फलात्मिकाया क्रिया वर्तते तस्यां क्रियायां किं प्रकृष्टत्वं वर्तते तत्र फलनिष्पत्तौ या फलनिष्पत्तिः यया क्रियया भवति तस्यां तस्याः क्रियायाः यः आश्रयः भवति तत्र प्रकृष्टत्वं विवक्षितम्। अतः अर्थात फल की निष्पत्ति जिस क्रिया के द्वारा होती है, जिस व्यापार के द्वारा होती है, उस व्यापार में ही प्रकृष्टत्व विवक्षित है। एवंच साधकतमं साधक शब्दस्य मया अर्थः उक्तः एव यद फलनिष्ठ जन्यता निरूपिता जनकतावान यह भवति सह भवति साधकः। एवं और अथच तस्यां क्रियायाम एव फलनिष्पत्ति भूतायां क्रियायाम एव प्रकृष्टत्वं विवक्ष्यते। द्वितीयं पदमस्ति कारणम्। क्रियते अनेन इति कारणम्। करण शब्दस्य को अर्थः क्रियते अनेन इति कारणम्। क्री धातुः वर्तते, करणे अर्थे लिटु प्रत्ययः वर्तते। करण शब्देपि करणे अर्थे लिटु प्रत्ययः। लिटु प्रत्ययस्य करणार्थक लिटु प्रत्ययस्य अर्थः कः मया उक्तः यत् करणार्थक लिटु प्रत्ययस्य अर्थः भवति जनकता जनकत्वम्। अथ च क्री धातोः कः अर्थः यत्नः। क्री धातोः यत्नः अर्थः। अत्र हि उत्पत्ति रूपम उत्पत्ति अनुकूलो यत्ने उत्पत्ति रूपम फलम अत्र विवक्षिते। अतः करणं तदेव यत्र फलनिष्ठ जन्यता निरूपिता जनकताश्रयः यः भवति तदेव करणम्। एवं रीत्या साधकतमं करणञ्च अनयोः पदयोः अर्थः प्रकृति प्रत्यय विभागेन संपद्यते। यथा अतएव उक्तं क्रिया सिद्धौ प्रकृष्टोपकारकं करण संज्ञकं स्यात्। तो प्रक्रिया तम प्रत्ययस्यैव अर्थः कृतः प्रकृष्टो उपकारकत्वम्। उपकारकत्वं तु कारके वर्तते किन्तु प्रकृष्टत्वम् अर्थः आगतः तम प्रत्ययेन। प्रकृष्टत्वस्य पारिभाषिकः अपि अर्थः कृतः यत् यद् व्यापारानन्तरं यद् व्यापाराव्यवधानेन क्रियानिष्पत्तिः फलनिष्पत्तिः तत् प्रकृष्टत्वं। जिस व्यापार के अव्यवहित फलरूप क्रिया की फलात्मिका क्रिया की निष्पत्ति होती हो उसी को कहते हैं प्रकृष्ट। ऐसा जो प्रकृष्ट कारक होता है उसकी करण संज्ञा होती है और उस करण संज्ञक कारक में तृतीय विभक्ति का विधान होता है। इसलिए कर्तृकरणयोस्तृतीया इत्यनेन सूत्रेण किं कथितं यद कर्तरि अर्थे तृतीया विभक्ति भवति अथ च करणे अर्थे तृतीया विभक्ति भवति। कस्याः तृतीयायाः कारक तृतीयायाः कारक संज्ञाम् उद्दिश्य या तृतीया भवति कर्तरि अथवा करणे तस्याः तृतीयायाः अर्थः कर्तृत्वं तृतीयार्थः करणत्वं च तृतीयार्थः। उदाहरणं किमस्ति अस्य अग्रे तु उदाहरणम् आगमिष्यति यद् रामः बाणेन बालिनं जघान इति कर्तृवाच्यस्य इदं वाक्यं कर्मवाच्ये भवति रामेण बाणेन हतो बाली। यतः सिद्धान्तकौमुद्यां रामेण बाणेन हतो बाली इति वाक्यं दत्तं वर्तते। अतः प्रायः झटित्येव मनसि रामेण बाणेन हतो बाली इति वाक्यम् आगच्छति। किन्तु
रामेण बाणेन हतो वाली इत्यनेन रामेण बाणेन हतो वाली इति वाक्यं कर्मवाच्यस्य इदं वाक्यम्। अस्य वाक्यस्य यदा कर्तृवाच्ये परिवर्तनं क्रियते तदा वाक्यस्य स्वरूपं भवति रामः बाणेन बालिनं जघान। अत्र हन धातोः अर्थः प्राणवियोगानुकूल व्यापारः। हननं किं भवति? प्राणवियोगानुकूल व्यापारः एव हननं। तो हन धातोरर्थः प्राणवियोगानुकूल व्यापारः। प्राणवियोगः कस्य भवति? प्राणवियोगः वालिनः भवति। केन कारणेन भवति? तो बाणेन भवति। यदा बाणस्य संयोगः बालिना सह जातः तदा वालिनिष्ठस्य प्राणस्य वियोग वाली शरीरात् प्राणस्य वियोगः भवति। तो अत्र अब आप विचार करिए कि उसमें राम की भी भूमिका है। राम ने बाण छोड़ा और बाण जा करके बाली के लगा। यदि दो में से कोई एक न हो तो क्या बाण अपने से जा सकता है? नहीं जा सकता। और राम के होने पर भी अगर बाण नहीं है, बाण का उन्होंने संधान नहीं किया, तब भी प्राण वियोग नहीं हो सकता। इसलिए बाली का जो प्राण वियोग है, उस बाली के मरण के दोनों उपकारक हैं। राम भी उपकारक है, माने कर्ता भी उपकारक है और बाण भी उपकारक है। लेकिन विचार ये करना है कि उपकारकत्व तो दोनों में है, लेकिन प्रकृष्ट उपकारकत्व किसमें है? तो प्रकृष्ट उपकारकत्व बाण में है। क्योंकि कोई व्यक्ति अपने सर से, अपने धनुष से प्रत्यंचा से बाण छोड़ भी दिया, लेकिन जिसको उद्देश्य करके वो बाण छोड़ा है, अगर उसके साथ बाण का संयोग नहीं हुआ, जिसको क्षेत्रीय भाषाओं में कहते हैं निशाना चूक गया, तो यदि बाण का संयोग उसके साथ नहीं हुआ तो प्राण वियोग नहीं होता। इसका मतलब कर्ता के द्वारा अपना व्यापार कर देने के अनंतर भी यदि बाण अपना व्यापार नहीं करेगा, बाण का व्यापार है उसके साथ संयोग होना, तो जिसको उद्देश्य करके बाण का त्याग हुआ, यदि उसके साथ उसका संयोग नहीं हो रहा बाण का, तो फल जो प्राण वियोग फलात्मिका जो क्रिया है, प्राण वियोग रूपा फलात्मिका जो क्रिया है, उस क्रिया की निष्पत्ति नहीं हो सकती है। इसलिए उपकारकत्व तो दोनों पर कर्ता यानी राम और बाण दोनों में उपकारकत्व होने पर भी प्रकृष्ट उपकारकत्व बाण के व्यापार के बाण व्यापाराव्यवधानानंतर ही प्राण वियोग रूप क्रिया की निष्पत्ति होती है। इसलिए प्रकृष्ट उपकारकत्व बाण में ही है, राम में नहीं है। अतः बाण की ही कर्ण संज्ञा होती है। भवन्तः जानन्ति यद कश्चन आखेटकः यदा कमपि जीवम उद्दिश्य बाण मुंचनं करोति, मुंचनेपि बाणे तावद् तस्य जीवस्य प्राण वियोगः तावद् न भवति यावत् आखेटकेन मुंचितस्य बाणस्य संयोगः तेन जीवेन सह न तज्जीव शरीरेण सह न भवति। अतः सत्यमस्ति यद उपकारकत्वं सहायकत्वं आखेटके वर्तते अथ च तद मुंचिते बाणे वर्तते, किंतु दृश्यते यदि
आखेटकेन मुञ्चितस्य बाणस्य यदि संयोगः न जातः तज्जीव शरीरेण तज्जीवाधार शरीरेण सह तदा तस्मात् शरीरात् तज्जीवस्य तद प्राणस्य वियोगः न भवति। एवञ्च आखेटकस्य उपकारकत्वेपि आखेटक मुञ्चित बाणस्य अतीव उपकारकत्वं वर्तते। अतः प्रकृष्ट उपकारकत्वं बाणे एव। अतः प्रकृष्ट उपकारकत्वेन बाणस्यैव करणसंज्ञा न तु बाणमोचकस्य। एवं रीत्या रामः बाणेन बालिनं जघान इत्यत्र प्राणवियोगानुकूल व्यापारः तस्मिन् प्राणवियोगात्मिका या क्रिया तस्यां तद्क्रिया निष्पत्तौ प्रकृष्टुपकारकत्वं विद्यते बाणे। अतः बाणस्य करणसंज्ञा अथ च कर्तृकरणयोस्तृतीया इत्यनेन तृतीया। अत्र एकः विशेषः वर्तते यद् व्याकरणनिकाये फलव्यापारौ धात्वर्थः इति सिद्धान्तः। तद् धातुवृत्तीयः व्यापारः धातुनिष्ठं च यत् फलं तत् फलं स च व्यापारः कर्तृवृत्तिरेव भवति। यस्य करणसंज्ञा जायते तद करणवृत्तीयः व्यापारः सः व्यापारः धातुलभ्यः न भवति। कर्तृवृत्ति व्यापारः धातुलभ्यः किन्तु करणवृत्ति व्यापारः धातुलभ्यः न भवति। अतः करणतृतीयायाः व्यापाराश्रयः अर्थः कर्तृतृतीयायाः आश्रयः अर्थः इति भेदः वर्तते इति कश्चन विशेषः वर्तते इत्यैव इति उक्त्वैव अत्र अद्य विरमामि। अनन्तरं यस्वः तमपग्रहणस्य किं फलम् अस्मिन् सूत्रे इति तमपग्रहणस्य फलं प्रतिपाद्य अग्रिमं यत् सूत्रं भविष्यति तद् सूत्रविषयेपि चर्चां करिष्यामि इत्यैव विरमामि।